कृपया व्हिडिओ आवडल्यास व्हिडिओला लाईक, शेअर तसेच भक्तिशक्ती चॅनेलला सबस्क्राईब नक्की करा। दन्ताभये चक्रधरोदधानं कराग्रहस्वर्णघटं त्रिनेत्रं द्रुताब्जयालिङ्गितमब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। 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 दन्ताभये चक्रधरोदधानं कराग्रहस्वर्णघटं त्रिनेत्रं। धृताब्जयालिङ्गितमब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे दन्ताभये चक्रधरो दधानं कराग्रगस्वर्णघटं त्रिनेत्रं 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 धृताब्जयालिङ्गितमब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे दन्ताभये चक्रधरो दधानं कराग्रगस्वर्णघटं त्रिनेत्रं। धृताब्जयालिङ्गितमब्धिपुत्रया लक्ष्मीगणेशं कनकाभमीडे। दन्ताभये चक्रधरो दधानं कराग्रहस्वर्णघटं त्रिनेत्रं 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 धृताब्जया।